द्वौ राजकुमारौ दृढव्रतः त्रिविक्रमः पुनरपि वृक्षसमीपं गत्वा शवं स्कन्धे आरोप्य यथा पूर्वं वेगेन श्मशानं प्रति प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, राजन्, मध्यरात्रे एतस्मिन् श्मशाने भवान् निर्भयेन श्रद्धया च किमर्थं कार्यरतः अस्ति? अहं चिन्तयामि यत् भवतः लक्ष्यम् अन्यत् किमपि स्यात् इति। एतदर्थं भवान् मृत्युं सम्मुखीकर्तुम् अपि सिद्धः खलु? भवादृशौ एव निर्भीकौ, दृढचित्तौ, आदर्शगुणानाम् आराधकौ च पूर्वम् आस्ताम्। लक्ष्यस्य प्राप्त्यर्थं ताभ्यां यः महान् परिश्रमः कृतः, अनेकानि कष्टानि यानि सम्मुखीकृतानि, तानि सर्वाणि व्यर्थानि अभवत्। तां कथां स्मरतः ममापि मनसि भवतः विषये महती एव चिन्ता उत्पन्ना अस्ति। भवतः स्थितिः अपि तयोः इव न स्यात् खलु? अतः अहम् अवश्यं तयोः कथां श्रावयामि। तेन वा भवान् आत्मानं परिष्कृत्य विवेकं प्राप्य एतत् व्यर्थकार्यं परित्यजेत् इति। अनन्तरं वेतालः कथाम् आरब्धवान्। प्रणयपुरराज्यं चन्दनपुरराज्यस्य प्रतिवेशिराज्यम्। तत् राज्यद्वयमपि प्रचण्डगिरिराज्यस्य अधीनम् आसीत्। चन्दनपुरराज्यस्य राज्ञः चन्दनदत्तस्य एका एव पुत्री। तस्याः नाम जयन्ती इति। सा अत्यन्तं सुन्दरी। चन्दनदत्तः स्वपुत्रीं पुत्रवत् पालयन् तस्यै सर्वविधक्षत्रियोचितशिक्षणस्य व्यवस्थां कारितवान्। यदा सा प्राप्तवयस्का अभवत् तदा तस्याः सौन्दर्यं विकसितम्। कदाचित् सा सखीभिः सह विहारार्थं वनं गतवती। तदा भिल्लकुलस्य प्रमुखः कश्चित् एकं लघुं श्वेताश्वम् उपायनरूपेण तस्यै दत्तवान्। सा तम् अश्वम् अश्वशालायां स्थापयित्वा तस्य निमित्तं सर्वाः व्यवस्थाः कृतवती। सा प्रतिदिनं स्वहस्तेन एव तस्मै तृणं जलं च ददाति स्म। एतस्य उपरि उपविश्य सञ्चारः करणीयः इति राजकुमार्याः इच्छा अभवत्, किन्तु सा अश्वचालनं न जानाति स्म। अतः सा महता प्रयत्नेन पक्षाभ्यन्तरे एव अश्वचालनम् अभ्यस्तवती। वेगेन अश्वचालेन अपि समर्था अभवत् सा। अश्वः अपि वायुवेगेन धावति स्म। यथा श्वेतः अश्वः धावति तथा धावितुम् अश्वशालायां स्थितेषु अश्वेषु कोऽपि समर्थः न आसीत्। तेषु एव दिनेषु प्रचण्डगिरिराज्यस्य ग्रामवासिनः राज्ञः समीपं गत्वा, महाप्रभो, वनजनाः अस्माकं क्षेत्रस्य सस्यानि नाशयन्तः सन्ति, कृपया वयं रक्षणीयाः इति निवेदितवन्तः। प्रजानां प्रार्थनां श्रुत्वा महाराजः झटिति पुत्रम् आदिष्टवान् यत् ते गजाः निग्रहणीयाः इति। पितुः आज्ञाम् अनुसृत्य राजकुमारः रुद्रकेतुः कैश्चित् सैनिकैः सह अरण्यं प्रति प्रस्थितवान्। सैनिकेषु पश्यत्सु केचन गजाः ग्रामस्य दिशि प्रस्थिताः। तदा केचन सैनिकाः भेरीवादनम्, अन्ये केचन बाणवर्षणं च कृतवन्तः। अनिरीक्षितरूपेण जातात् प्रहरात् भीताः गजाः पुनश्च अरण्यं प्रति अधावन्। प्रातः राजकुमारः रुद्रकेतुः सैनिकैः सह चन्दनपुरस्य राज्ञः चन्दनदत्तस्य समीपं गतवान्। चन्दनदत्तः रुद्रकेतोः स्वागतं कृत्वा वासव्यवस्थां कल्पितवान्।
तस्मिन् काले रुद्रकेतुः राजकुमारीं जयन्तीं दृष्टवान्। तस्याः सौन्दर्येण आकृष्टः सः निर्णीतवान् यत् एषा एव मया परिणीतव्या इति। पुनः कदाचित् सः श्वेतम् अश्वं दृष्ट्वा चन्दनदत्तम् अवदत्, अहो, अश्वः नाम एषः एव, मह्यम् एषः अश्वः आवश्यकः इति। तस्मिन् एव समये जयन्ती तेन मार्गेण गच्छन्ती आसीत्। सा रुद्रकेतोः वचनं श्रुतवती। अस्माकं परतया भवते लघु उपायनरूपेण एतम् अश्वं ददामि। कृपया अश्वं नयतु भवान् इति अवदत्। केषाञ्चित् दिनानाम् अनन्तरं नवरात्रोत्सवः आगतः। तस्य उत्सवस्य निमन्त्रणं स्वीकृत्य प्रणयपुरस्य युवराजः वैभववर्मा चन्दनपुरम् आगत्य चन्दनदत्ताय निमन्त्रणं दत्तवान्। युवराजः स्वयं तत्र आगतवान् यत् तस्य कारणम् अन्यत् एव आसीत्। जयन्ती वैभवौ परस्परम् अनुरक्तौ आस्ताम्। तद्दिने सायं यदा जयन्ती वैभववर्मणा मिलितवती तदा अश्वसम्बन्धिनीं वार्तां निवेदयन्ती खेदेन, अहं रुद्रकेतवे अश्वं तु दत्तवती, किन्तु अश्वदानविषये मम महान् खेदः अस्ति। कृतस्य कृत्यस्य विषये अद्यापि पश्चात्तापम् अनुभवामि। अन्यच्च रुद्रकेतोः अहङ्कारप्रवृत्तिः अपि मां बाधते इति। तदा युवराजः वैभववर्मा, सः चक्रवर्तिनः पुत्रः, वयं तु सामन्ताः, अतः भवती अश्वं विस्मरति चेत् एव वरम् इति भाति इति वदन् जयन्तीं समाश्वासितवान्। परेत्यवी एव वैभववर्मा स्वराज्यं प्रति गतवान्। तत्र कस्यचित् मन्दिरस्य नवीकरणं प्रचलति स्म। यदा कर्मकराः प्राचीनां भित्तिं पातयन्तः आसन्, तदा तैः प्रकाशमानः कश्चित् नीलमणिः दृष्टः। वैभवः तस्य पिता च निश्चितवन्तौ यत् नवरात्रोत्सवसमये देव्यै समर्प्यमाणे मुकुटे एषः मणिः योजनीयः इति। गुप्तचरद्वारा एषः विषयः रुद्रकेतुना ज्ञातः। अनुक्षणं सः वैभववर्मणः पित्रे वीरसेनाय आदेशं प्रेषितवान्। सद्यः काले एव मम राज्याभिषेकः भविष्यति। मम तीव्रा इच्छा अस्ति यत् भवतः राज्ये प्राप्तः मणिः मम मुकुटे शोभताम् इति। अतः भवान् शीघ्रमेव तं मणिं मह्यं प्रेषयतु इति। विषयं ज्ञात्वा वीरसेनः चिन्ताक्रान्तः जातः। एतद् दृष्ट्वा वैभववर्मा पितरम् अपृच्छत्, पितः, किमर्थं व्याकुलता? वयं तु मणिं स्वनिमित्तम् उपयोक्तुं न इष्टवन्तः, देव्यैः खलु इति चिन्तितम् आसीत्। तर्हि राजकुमाराय दानविषये चिन्ता किमर्थम्? मणेः दानेन प्रजाः अपि सुखिन्यः स्युः इति। सप्ताहाभ्यन्तरे वैभवः प्रचण्डगिरिं गत्वा रुद्रकेतवे मणिं समर्पितवान्। ततः सप्ताहानन्तरं प्रणयपुरे नवरात्रोत्सवः आरब्धः। पूर्वदिने एव चन्दनपुरतः राजा, राज्ञी जयन्ती च प्रणयपुरे उपस्थिताः आसन्। उत्सवस्य अन्तिमदिने राजकुमारः रुद्रकेतुः तत्र आगतवान्। वीरसेनः तत्र भव्यस्वागतं कृतवान्। परेद्यवि प्रातः वसन्तोत्सवः आरब्धः। राजगृहस्य पुरतः हरिद्रा चन्दन कुङ्कुमेन युक्तं जलं सुवर्णपात्रे स्थापितवान् आसीत् वैभववर्मा। लघुपात्रे ततः जलं स्वीकृत्य तेन जयन्त्याः उपरि सेचनं कृतवान् सः। जयन्ती कोपं प्रदर्शयन्ती इव वैभववर्मणः हस्तात् पात्रम् आकृष्य तस्य उपरि जलसेचनं कर्तुं तम् अनुसृतवती। एतद् दृश्यं दृष्ट्वा रुद्रकेतुः असूयाग्रस्तः अभवत्। सः चिन्तितवान् यत् विलम्बकरणेन जयन्ती कदाचित् हस्तच्युता भवेत् इति। अतः सः झटिति उत्थाय
चन्दनदत्तस्य समीपं गत्वा राजन्, आगामि कार्तिकद्वादश्यां मम राज्याभिषेकः भविष्यति। तस्मिन् शुभावसरे अहं भवतः पुत्रीं जयन्तीं परिणेतुम् इच्छामि। भवतः आक्षेपः कोऽपि नास्यात् इति भावयामि इति अवदत्। राजकुमारस्य वचनं श्रुत्वा चन्दनदत्तः हतप्रभवः अभवत्। पार्श्वे उपविष्टः वीरसेनः अपि आश्चर्यचकितः सन् चन्दनदत्तस्य मुखं दृष्टवान्। अनन्तरं द्वौ अपि मौनम् आश्रितवन्तौ। तयोः मौनस्य रहस्यं जानन् रुद्रकेतुः क्रुद्धः सन्, यदि भवान् पुत्र्याः विवाहं मया सह निर्वर्तयितुं न इच्छामि तर्हि स्पष्टं वदतु तावत्। यत् अहं प्राप्तुमिच्छामि तत् कथञ्चित् प्राप्स्यामि एव इति उक्तवान्। अनतिदूरे एव स्थितौ जयन्ती वैभवौ रुद्रकेतोः ध्वनिं श्रुतवन्तौ। उभौ अपि समीपम् आगत्य चन्दनदत्तं पृष्टवन्तौ किम् अभवत् इति। किन्तु चन्दनदत्तः स्वस्य असहायकतां प्रदर्शयितुं न इष्टवान्। तदा रुद्रकेतुः एव उक्तवान्, प्रवृत्तम् अहं विवृणोमि। भवती सद्यः काले एव प्रचण्डगिरेः महाराज्ञी भविष्यति। एताम् आनन्दस्य वार्तां श्रुत्वा भवत्याः पिता आनन्देन दिङ्मूढः अभवत्। अतः तस्य मुखात् शब्दाः न निर्गच्छन्ति इति। रुद्रकेतोः वचनं श्रुत्वा जयन्ती अनुक्षणं, क्षम्यताम् राजकुमार, अहं भवतः प्रस्तावं तिरस्कृतवती अस्मि। अहं भवता सह मम विवाहस्य प्रस्तावं सर्वथा न इच्छामि, यतः मया कः परिणेतव्यः इति एतावता एव निश्चितम् अस्ति इति अवदत्। तदा क्रुद्धः रुद्रकेतुः, अहो, एषः वा विषयः? एषः वैभववर्मा तु सामन्तपुत्रः। अहं श्वः एव पितुः अनुज्ञां प्राप्य भवत्याः वैभववर्मणः च राज्यम् आक्रम्य वशीकरिष्यामि। तदा भवत्याः वैभववर्मा मरणदण्डात् विमोचनं प्राप्तुं न शक्नोति। अनन्यगतिकया भवत्या विवाहप्रस्तावः अङ्गीकरणीयः एव भविष्यति इति उक्तवान्। वैभववर्मा रुद्रकेतोः वचनं सोढुम् अशक्नुवन् उक्तवान्, एतावान् आवेशः न शोभते राजकुमार। ज्येष्ठैः अपि मम जयन्त्याः च विवाहार्थम् अनुमतिः दत्ता अस्ति। वैयक्तिककारणेन अस्माकं राज्यस्य उपरि आक्रमणकरणं धर्मविरुद्धम् इति। वैभववर्मणः वचनेन रुद्रकेतोः कोपः प्रवृद्धः। क्रोधोन्मत्तः सः, मूर्ख, जिह्वायाः नियन्त्रणं भवतु। भाविनः महाराजस्य मम पुरतः धार्ष्ट्र्यं प्रदर्शयति खलु भवान्? शिष्टाचारः किं न ज्ञायते इति अपृच्छत्। अपरक्षणे वैभववर्मा खड्गस्य अपि हस्तं स्थापयन्, राजकुमार, किं विवादेन? उभौ अपि खड्गयुद्धं करवाव। यः जयं प्राप्स्यति सः जयन्तीं परिणेयतु। एतस्मात् त्रिषु अपि राज्येषु युद्धभीतिः अपगता भविष्यति। खड्गः ध्रियताम् इति अवदत्। वैभववर्मणः पराक्रमयुक्तं वचनं श्रुत्वा रुद्रकेतुः क्षणकालं दिग्भ्रान्तः। किञ्चित् विचिन्त्य सः शान्तस्वरेण अवदत्, वैभववर्मन्, खड्गयुद्धस्य का वा आवश्यकता? जयन्तीनिमित्तं खलु तादृशयुद्धस्य प्रस्तावः उत्पन्नः। जयन्तीं भवान् एव परिणयतु, सुखेन जीवतु च। तस्याः विषये मया अनुचितव्यवहारः दर्शितः। तदर्थम् अहं खिन्नोऽस्मि, तां क्षमां याचे इति। वेतालः एवं कथां समाप्य अवदत्, राजन्, श्वेताश्वे विशेषप्रीतिमती अपि राजकुमारी जयन्ती रुद्रकेतवे तं दत्तवती। दानानन्तरं पश्चात्तापम् अनुभवती च। वैभववर्मा अपि प्रवृत्तस्य विस्मरणं श्रेयसे इति ताम् उपदिष्टवान्। प्राप्तं नीलमणिम् अपि सः रुद्रकेतवे उपायनीकृतवान्। एतस्य सर्वस्य अवलोकनात् अवगम्यते यत्
रुद्रकेतुः वैभववर्मा भीतः इति। एतादृशः सः जयन्तीविषये किमर्थं वा खड्गमाकृष्य रुद्रकेतुं सम्मुखीकर्तुम् उद्युक्तः? तेन यदा खड्गः गृहीतः तदा रुद्रकेतुः किमर्थं वा भवान् एव जयन्तीं परिणीय सुखेन जीवतु इति उक्तवान्? किं भीरुः सः? मम तु भासते यत् उभौ अपि राजकुमारौ भीरु स्वार्थैकचिन्तकौ च इति। न तयोः स्थिरता न वा निर्भीकता। आत्मनः बलशालित्वं ख्यापयितुम् इच्छन्तौ तौ नटौ एव खलु। मम एतेषां सन्देहानां समाधानं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनेन स्थातुम् अशक्तः त्रिविक्रमः अवदत्, स्वार्थैकपरता, बुद्धिमत्ता इत्यादयः तत्तजनस्य स्वभावम् अनुलक्ष्य निर्णेतव्याः। रुद्रकेतुः वैभववर्मा च जयन्त्याः सौन्दर्यं दृष्ट्वा तां परिणेतुं सिद्धौ आस्ताम्। एतावता एव तौ स्वार्थिनौ इति निर्णयः न उचितः। यदा पराजयसम्भावना दृश्यते तदा महाशूरः अपि युद्धात् विस्मरति। तावता सः भीरुत्वेन निर्देष्टुं न अर्हः। जयन्त्याः निमित्तं युद्धम् आवयोः उभयोः मध्ये एव प्रवर्तताम् इति उक्त्वा वैभववर्मा खड्गं गृहीतवान्। सामान्यजनानां पीडनं न इष्टवान् सः। व्यक्तिगतकारणस्य निमित्तं देशत्रयस्य कष्टे पातनम् अनुचितम् इति तस्य निर्णयः आसीत्। रुद्रकेतुः अपि प्रजानां हितार्थं न्यायमार्गम् अनुसर्तुम् इष्टवान्। अतः सः विवादपरिहारे मतिं कृतवान्। यद्यपि सः किञ्चित् रुक्षः तथापि बुद्धिमान् विवेकी च इत्यत्र नास्ति सन्देहः। अतः एव तेन तादृशः निर्णयः कृतः। अतः वैभववर्मा रुद्रकेतुः वा न भीरु न वा स्वार्थैकचिन्तकौ इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः अदृश्यः भूत्वा वृक्षस्य शाखाम् अवलम्बितवान्।